ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। त्रिंशत्तमः श्लोकः अस्ति, उच्चारणं कुर्मः। देहाभिमाने गलिते देहाभिमाने गलिते विज्ञाते परमात्मनि विज्ञाते परमात्मनि यत्र यत्र मनो याति यत्र मनो याति तत्र तत्र समाधयः। तत्र समाधयः। भिद्यते हृदयग्रन्थिः भिद्यते हृदयग्रन्थिः चिद्यन्ते सर्वसंशयाः। छिद्यन्ते सर्वसंशयाः। हीयन्ते चास्य कर्माणि क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। तस्मिन् दृष्टे परावरे। एवं पश्यामः चेत् त्रिंशत्तमे श्लोके एव ग्रन्थस्य उपदेशस्य यः विषयः सः विषयः तु समाप्तः भवति। यतोहि त्वं पदार्थः सूचितः तत्पदार्थः सूचितः तत्त्वम् इत्यनयोः ऐक्यमपि दर्शितम्। जीव ब्रह्म जीवयोः जीव ब्रह्मात्मनोः ऐक्यमपि दर्शितम्। पुनः तदनुसारं तेन बोधेन देहाभिमानः अपि गतः। देहाभिमानः गतः परमात्मज्ञानेन। तस्मात् नित्यम् अस्माकं जीवन मुक्ति अवस्था
यतो हि तेन परमात्मज्ञानेन सर्वसंशयानां छेदनं जातम्, अविद्या काम कर्म निवृत्ति अभवत्, ग्रंथिछेदनम् अभवत्, एकवारं साक्षात्कारः अभवत्, अनन्तरम् इतः परं जीवनम् अस्ति चेदपि तज्जीवनं तस्मिन् जीवने जायमानं यत्किमपि अस्ति तत् न शोककरं न मोहकरं, शोकमोहनिवृत्तिः अस्ति। एतदेव तु उद्देशः आसीत् उपदेशस्य। उपदेशकार्यं समाप्तम्। तथापि ईश्वरः, ईश्वररूपः गुरुः, उपनिषद अथवा अस्माकम् एषा या विद्या अस्ति न तथा सामान्यतः सर्वैः सहजतया प्राप्तः भवति, अथवा एषा विद्या प्राप्ता भवति। प्रयासः आवश्यकः भवति, इतोपि प्रयत्नः करणीयः भवति। अतः यावत् कालपर्यन्तम् अस्माकं जीवने एषः उपलब्धिः न भवति तावत् कालपर्यन्तं निरन्तरं प्रयासः आवश्यकः इति एतत् अग्रिमवर्णनद्वारा अस्माभिः अवगन्तुं शक्यते। यतो हि विद्यायाः उपदेशः समाप्तः, उपदेशस्य फलमपि निर्दिष्टं, तदनुसारम् अस्माभिः प्रयासः कृतः, परन्तु यावत् कालपर्यन्तं यद्यपि सर्वं निर्दिष्टं, परन्तु सर्वं निर्दिष्टम् अस्माभिः साक्षात्कृतं वा, यदि अस्माभिः साक्षात्कृतं नास्ति तर्हि तत्र इतोपि अन्यथा विद्योपदेश समकाले एव साक्षात्कारस्य समाप्तिः स्यात्, साक्षात्कारः जातः स्यात्, न जातः। अर्थात इतोपि कुत्रचित् अवगन्तुं चिन्तयितुम् इतोपि किमपि तादृशम् आवश्यकमस्ति येन तत् क्षणम् आगच्छेत्। अतः तदर्थं पुनः अन्यविधया, इत्युक्ते देहमधिकृत्य यदा जीवः इति उच्यते ब्रह्म परमात्मा, तदा अयं जीवः व्यवहारं करोति, यद्यत् व्यवहारं करोति तत् तस्य जीवस्य अवस्था यदा उच्यते तदा वस्तुतः जीवस्य अवस्था भवितुमर्हति वा इति। जीवस्य अवस्था उच्यते चेत् केन कारणेन तत् कारणमपि ज्ञातव्यं भवति, बोद्धव्यं भवति। एतत् विचार्य अग्रिमश्लोकस्य प्रारम्भः भवति। इत्युक्ते जीवस्वरूपवर्णनम् अस्ति। इतः परम् अग्रिमश्लोकेषु आरम्भः जीवस्वरूपवर्णनस्य आरम्भः अस्ति। अग्रिमश्लोकं पश्यामः। अवच्छिन्नश्चिदाभासः अवच्छिन्नचिदाभासः तृतीयः स्वप्नकल्पितः तृतीयस्वप्नकल्पितः विज्ञेयस्त्रिविधो जीवः विज्ञेयस्त्रिविधो जीवः तत्राद्यः पारमार्थिकः पारमार्थिकः
अवच्छिन्नः चिदाभासः तृतीयः स्वप्नकल्पितः विज्ञेयः त्रिविधः जीवः तत्र आद्यः पारमार्थिकः इति पदच्छेदः। जीवः त्रिविधः विज्ञेयः। जीवः त्रिविधः विज्ञेयः। अवच्छिन्नः चिदाभासः स्वप्नकल्पितः तत्र तृतीयः चिदाभासः तृतीयः स्वप्नकल्पितः तत्र तृतीयः स्वप्नकल्पितः आद्यः पारमार्थिकः। एतद्द्वयं निर्दिष्टं चेत् मध्ये यदस्ति तद् द्वितीयः इति चिन्तनीयम्। तृतीयः स्वप्नकल्पितः आद्यः आद्यः इत्युक्ते अवच्छिन्नः इति प्रथमः। अन्ते किमस्ति स्वप्नकल्पितः तदा मध्ये किम् अवशिष्टं चिदाभासः। अर्थात अन्वयस्य एकः प्रकारः जीवः त्रिविधः विज्ञेयः तत्र स्वप्नकल्पितः तृतीयः पारमार्थिकः आद्यः द्वितीयः इन्टू ब्रेकेट द्वितीयः चिदाभासः इति। अथवा एवमपि अन्वयं कर्तुं शक्नुमः। अवच्छिन्नः चिदाभासः स्वप्नकल्पितः त्रिविधः जीवः अनन्तरं पुनः तत्र आवश्यकं चेत् कॉमा कृत्वा अग्रे तत्र आद्यः पारमार्थिकः तृतीयः स्वप्नकल्पितः विज्ञेयः अथवा तृतीयः स्वप्नकल्पितः आद्यः पारमार्थिकः विज्ञेयः इत्यपि अन्वयक्रमः अस्ति। उभयथा अपि अन्वयं द्रष्टुं शक्नुमः। अस्तु, अवच्छिन्नः इत्युक्ते किम्? अवच्छिन्नः इत्युक्ते अव इति परितः समन्तात् यत् समग्रम् अस्ति तस्मिन् एकत्र यस्य कस्यापि प्रतीतिः भवति सा प्रतीतिः यस्मिन् स्थाने अस्ति तत् स्थानं तद् यत् वस्तु अस्ति तद् वस्तु गृह्णाति। अतः तत्र तस्य स्थानस्य बोधः न भवति परन्तु तस्मिन् स्थाने अन्यस्य तस्य विद्यमानस्य पदार्थस्य बोधः भवति। उदाहरणं यथा अत्र भवतां पुरतः उत्पीठिका अस्ति। उत्पीठिकायाः एकस्मिन् भागे मध्ये अथवा यत्र कुत्रापि पुस्तकं स्थापितमस्ति। इदानीम् उत्पीठिकायाः यस्मिन् भागे पुस्तकमस्ति तत्र तस्य पुस्तकस्य यत्र प्रतीतिः अस्ति पुस्तकं कुत्र अस्ति? उत्पीठिकायाम् अस्ति। पुस्तकं कुत्र अस्ति? उत्पीठिकायाम् अस्ति।
अतः उत्पीठिकायाः यावान् भागः पुस्तकेन गृहीतः सा सः भागः उत्पीठिकायाः पुस्तकद्वारा छिन्नः। छिन्नः इत्युक्ते तत्र भेदः अभवत्। अतः सः छिन्नः अर्थात भिन्नः भागीकृतः यः भागः अस्ति सः भागः कस्य उत्पीठिकायाः अस्ति। अतः उत्पीठिका अवच्छिन्ना भवति। उत्पीठिका अवच्छिन्ना इति उच्यते। इति लघु उदाहरणं। किञ्चित् बृहदुदाहरणं स्वीकुर्मः। शास्त्रीयम् उदाहरणं घटः। घटः इति आकाशः इति। इदानीम् आकाशः सर्वव्यापकः अस्ति, सर्वत्र अस्ति। घटः आकाशे भविष्यति अथवा आकाशात् बहिः भविष्यति? आकाशे भविष्यति। यदि आकाशात् बहिः भवति तर्हि आकाशः सर्वव्यापकः वक्तुं न शक्यते। सर्वव्यापकः इत्युक्ते सर्वत्र अस्ति। सर्वत्र अस्ति इत्युक्ते न किञ्चित् अपि स्थानं कुत्रापि कल्पनायामपि आनेतुं शक्यते। घटः आकाशः इति पृथक्, घटः इति पृथक्। घटः तु आकाशः नास्ति। घटः घटः अस्ति, आकाशः आकाशः अस्ति। एवं चेत् घटः कुत्र भविष्यति? आकाशे एव भविष्यति। आकाशस्य एकस्मिन् स्थाने भविष्यति, यत्र कुत्रापि। इदानीम् आकाशस्य यस्मिन् स्थाने घटः अस्ति सः आकाशः तेन घटेन अवच्छिन्नः इति उच्यते। स्पष्टम्? अवच्छिन्नः इति पदस्य अर्थः स्पष्टः। सः घटः यस्मिन् आकाशे, यस्मिन् इत्युक्ते आकाशः एव अस्ति। आकाशे अर्थात आकाशस्य यस्मिन् भागे यत्र अस्ति तावत् परिमाणं तत्परिमाणकम् आकाशम् अवच्छिन्नत्वेन उच्यते। अतः घटः घटेन अवच्छिन्नः चेत् घटावच्छिन्नः। करकेन अवच्छिन्नः चेत् करकावच्छिन्नः। चषकेन अवच्छिन्नः चेत् चषकावच्छिन्नः। कूप्या अवच्छिन्नः चेत् कूप्यावच्छिन्नः। लेखन्यावच्छिन्नः चेत् लेखन्यावच्छिन्नः। गृहेण अवच्छिन्नः चेत् गृहावच्छिन्नः। मठेन अवच्छिन्नः चेत् मठावच्छिन्नः। इदानीम् आकाशम् अधिकृत्य वयं विचारं कुर्वन्तः स्मः। अतः घटावच्छिन्नः आकाशः, मठावच्छिन्नः आकाशः। यतोहि अवच्छिन्नः घटः अवच्छिन्नः नास्ति। घटेन अवच्छिन्नः आकाशः चेत् घटः अवच्छेदकः अस्ति। घटः अवच्छेदकः भवति, अवच्छेद्यः भवति आकाशः। यथा घटावच्छिन्नः आकाशः तथैव दृष्टान्तद्वारा दार्ष्टान्तमपि पश्यामः। जीवः, अत्र कस्य अवस्था उच्यते? जीवस्य। अतः जीवः, यः जीवः इति उच्यते तस्य जीवस्य मूलभूतम् इत्युक्ते स्वरूपतया जीवः कः, स्वरूपं किम्, मूलभूतं स्वरूपं किं तस्य जीवस्य।
तद विषये इदानीम् अत्र उच्यते। अतः एका अवस्था अभवत् अवच्छिन्नावस्था जीवस्य। जीवस्य अवच्छिन्नावस्था इत्युक्ते अत्र यथा सर्वव्यापकः आकाशः इति उक्तं तथैव इति दृष्टान्ते। दार्ष्टान्ते सर्वव्यापकं ब्रह्म गृहीतं, विषयः गृहीतः। सर्वव्यापकं ब्रह्म चैतन्यं, चैतन्यं सर्वव्यापकमस्ति। तस्मिन् सर्वव्यापके चैतन्ये अंतःकरणम् इति, यथा सर्वव्यापके आकाशे घटः इति आसीत् तथैव सर्वव्यापके चैतन्ये ब्रह्मणि अंतःकरणम् इति एकः पदार्थः। इदानीम् एतदन्तःकरणं कुत्र वर्तते? चैतन्ये ब्रह्मणि। ब्रह्मणि चैतन्ये, चैतन्यस्य ब्रह्मणः एकस्मिन् भागे यतो हि अंतःकरणं तस्य सीमा अस्ति। अतः तदनुगुणम् अंतःकरणम् एकस्मिन् स्थाने वर्तते। यस्मिन् अंतःकरणम् अस्ति तत् किमस्ति? ब्रह्म चैतन्यं सर्वव्यापकं। यथा यस्मिन् घटः तत् किम्? आकाशं। तद्वत् यस्मिन् अंतःकरणं तत् किम्? चैतन्यं ब्रह्म। इदानीं तेन अंतःकरणेन ब्रह्मणः यावत् तत् स्थानम् इति स्थानदृष्ट्या चिन्तयामः, तत् स्थानं तेन अंतःकरणेन किमुच्यते? अवच्छिन्नम्। तेन अंतःकरणेन अवच्छिन्नं भवति। इदानीम् अवच्छिन्नम् इति अंतःकरणम् इदानीम् एतावता अस्माकं समस्या नास्ति। समस्या कदा भविष्यति? यदा अहंकारः तत्र उत्पद्यते तदा समस्यायाः आरम्भः भवति। तदेव उच्यते अंतःकरणं चैतन्यम्। इदानीं तस्मिन् चैतन्ये आकारः नास्ति, गुणाः न सन्ति, क्रियाः न सन्ति। अतः अक्रियः, निराकारः, निर्गुणः इति। इदानीं वयं यदा अहंकारं कुर्मः तदानीम् अत्र सर्वं दृश्यते। अहंकारः, कर्तृत्वं, भोक्तृत्वं सर्वमपि अस्ति। एवम् अस्ति चेत् न आसीत् चेत् कुतः आगतम् इति प्रश्नः भवति। तदागच्छति तादात्म्य कारणात्। दृष्टान्तं यथा दर्पणः अस्ति, दर्पणे प्रतिबिम्बनं भविष्यति। इदानीं प्रतिबिम्बम् अधिकृत्य प्रतिबिम्बं तु बिम्बस्य। बिम्बे मूलभूतं किमपि गुणादिकं किमपि नास्ति, परं प्रतिबिम्बे अहंकारम् अधिकृत्य अहमिति, सुन्दरः सुन्दरी इति अधिकृत्य दर्पणं त्यक्तुमपि इच्छा न भवति। कदाचित् भवन्तः चिन्तयेयुः कथं स्वामीजी एवं वदति दर्पणं त्यक्तुम् इच्छा न भवति। दर्पणस्यैव दृष्टान्तमस्ति सेल्फी।
यत्र कुत्रापि जनः गच्छति सेल्फी स्वीकरोति। किमर्थं? स्वस्य मुखं द्रष्टुं किल। मुखमिति वदामः चेत् स्वात्मानं द्रष्टुमेव। वस्त्रम् आभरणम् आभूषणम् इत्यादिकं किमपि अस्ति। अतः स्वस्य द्रष्टुं केवलं स्वस्य सेल्फी अपि जनाः स्वीकुर्वन्ति। कदाचित् सम्बन्धिभिः मित्रैः सह अपि स्वीकुर्वन्ति, परन्तु तत्र मूलं तु तदेव अस्ति, तादात्म्यं तद्द्रष्टुं तदर्थमेव। अतः सेल्फी इति दर्पणस्य एव चित्रम् अस्ति खलु, बिम्बस्य एव प्रतिबिम्बम्। एवमेव तत्र अहंकार कारणात् तादात्म्यं प्राप्तं, तस्मात् तादात्म्यात् एव अग्रे तस्य संसारः वर्धते। इदानीं यत्र पदार्थद्वयम् अस्ति, अतः तत्र एतस्यां स्थितौ इत्युक्ते घटः अस्ति, आकाशः अस्ति, आकाशे घटः अस्ति, अतः घटेन अवच्छिन्नम् आकाशं घटाकाशम् इति वदामः। तथैव अंतःकरणेन अवच्छिन्नं चैतन्यं तद्यदस्ति तच्चैतन्यम् इदानीं जीवः इति उच्यते। एतावता चैतन्यम् इति घट कारणात् अर्थात उपाधि कारणात्, घटः इत्युक्ते अस्माकं देहः घटः इति उच्यते, घटः एव अस्ति। एतस्मात् घटात् अर्थात उपाधिना चैतन्यम् एव उपाधिमधिकृत्य जीवः इति उक्तः। यतोहि प्राणधारण क्रियायाः आरम्भः इतः एव अभवत्। अतः जीव प्राणधारणे इति क्रियया किमुच्यते? जीवः। एकः अभवत् जीवः। इदानीम् अयमेव जीवः वयं स्वप्नं पश्यामः, स्वप्नं पश्यामः, स्वप्न जगति व्यवहारं कुर्मः, जागरणानन्तरं हस्ते किमपि न प्राप्यते, परन्तु तस्मिन् समये व्यस्तता भवति, बहु किमपि प्राप्यते, परन्तु जागरणे कौड़ी अपि न प्राप्ता। किं प्राप्तं? हस्ते किमपि नागतम्। अतः तत्सर्वं कीदृशमस्ति? कल्पितम्। स्वप्ने यत् किमपि आसीत्, जीवस्य व्यवहारः, धावनं, रोदनम्, आनन्दप्राप्तिः, भोजनं, सर्वं तत्सर्वं कल्पितं सिद्धम् अभवत्। अतः तस्मिन् समये इत्युक्ते निद्रार्थं यदा गतः, तस्मिन् समये यः कश्चन व्यवहारः अभवत्, सः व्यवहारः स्वप्ने अभवत्। तत् वयं स्वप्नं किमर्थं वदामः? यतोहि जाग्रद अवस्थायाः व्यवहारस्य अस्माकम् अनुभवः अस्ति। जाग्रद अवस्थायां यत् किमपि हस्ते भवति तद् हस्ते तिष्ठति। अतः जाग्रद अवस्थायाः दृष्ट्या स्वप्न अवस्था अपि अस्ति, परन्तु स्वप्नावस्थायां जाग्रद अवस्थायां च अयं भेदः अस्ति। स्वप्नावस्थायाः वस्तूनि तस्मिन् समये एव सन्ति, जागरणं यदा प्राप्तं
तदा तानि वस्तूनि न सन्ति। तस्मादेव जनाः सम्यक् भोजनं कृत्वा शयनं कुर्वन्ति, अनन्तरं स्वप्नं पश्यन्ति, स्वप्ने महती बुभुक्षा भवति, मरणं प्राप्स्यन्ति इति अस्ति। पुनः स्वप्ने सम्यक् भोजनं कुर्वन्ति, प्रातः जागरणं कृत्वा इदानीं भोजनं समाप्तमपि नास्ति, उत्थितवान् एव, तथापि महती बुभुक्षा अस्ति। यतो हि स्वप्नस्य जागृत अवस्थायां स्थितिः नास्ति। जागृत अवस्थायाः पदार्थानां स्वप्ने तादृशमेव सर्वमस्ति, परन्तु भुक्त्वा सुप्तश्चेदपि उदरं तु स्वप्नावस्थायां रिक्तमेव प्राप्तम् इत्युक्ते तदपि तत्र नास्ति। अतः द्वयोः भेदः अस्ति, भिन्नता अस्ति। द्वयोः भिन्नता अस्ति, परन्तु जागृत अवस्थायां सम्यक् भोजनं कः कृतवान्? भवान् एव कृतवान्, भवती एव कृतवती। पुनः स्वप्नावस्थायां सम्यक् बुभुक्षा कस्य आसीत्? भवतः एव आसीत्, भवत्याः एव आसीत्। स्वप्नावस्थायामपि भवान् उत भवती अनुभवं करोति स्म, जागृत अवस्थायामपि भवान् उत भवती अनुभवं करोति स्म। अतः अनुभविता यः अस्ति तस्मिन् भेदः नास्ति। अनुभविता तु, अनुभवकर्ता तु एकः एव अस्ति, भोक्ता एकः एव अस्ति, परन्तु अवस्थायां भेदः अत्र करणीयः भवति। यतः तस्मिन् समये तदासीत्, तदेतस्मिन् समये नास्ति, एतस्मिन् समये एतदस्ति, तत् तस्मिन् समये नासीत्। अतः अत्र अवस्था द्रष्टव्या भवति। इत्युक्ते भवतः, भवत्याः वा जागृत काले जागृत अवस्था, स्वप्न काले स्वप्नावस्था, अवस्था द्वयम् अभवत्। जागृत काले व्यवहारः क्रियते, अतः जीवः जागृत कालस्य व्यवहारकर्ता। स्वप्न काले अपि व्यवहारः क्रियते, तदा स्वप्न कालस्य व्यवहारकर्ता अपि जीवः। परमयं जीवः स्वप्न काले यत् किमपि अस्ति जागृत काले सर्वं मिथ्या इति जानाति खलु। मिथ्या इत्युक्ते कल्पितम्। कल्पितम् इत्युक्ते यथा जागृत अवस्थायां किमपि किमपि कल्पनां करोति तत्सर्वं वास्तविकं तु न भवति। यदि वास्तविकं भवति चेत् का अवस्था भवति? दृष्टान्तद्वारा विद्वांसः वदन्ति, स्वर्गलोके कश्चन एकः वृक्षः अस्ति, तस्य नामेव कल्पवृक्षः। मनुष्यः यत् कल्पयति अथवा जीवः यत् कल्पयति तत्सर्वं ददाति। तस्य वृक्षस्य अधः उपविश्य यत्किमपि कल्पयति, मोदकम् आवश्यकम्, उपस्थितं भवति, रसगोलकम् आवश्यकम्, उपस्थितं भवति, सर्वं भुक्त्वा निद्रा आवश्यकी, निद्रा अपि उपस्थिता भवति, निद्रा देवी अपि आगच्छति। अनन्तरम् इदानीं पर्याप्ता अभवत् निद्रा, निद्रा गच्छति अपि। किमपि कार्यं नास्ति, पुनः तस्य स्मरणं भवति। किम्? अत्र तु पश्यति सर्वत्र मनुष्याः न दृश्यन्ते, केऽपि न सन्ति, केवलं वनमेव अस्ति। वने तु सिंहः भवति इति, वने सिंहः भवति इति चिन्तयति चेत् सिंहः उपस्थितः भवति। सिंहः सिंहं दृष्ट्वा जनाः किं चिन्तयति? एषः मां खादिष्यति, प्राणरक्षणं। सिंहं दृष्ट्वा एव चिन्तनं भविष्यति प्राणरक्षणविषये, खादिष्यति इति। खादिष्यति इति चिन्तनमात्रमेव तेन करणीयम्। यथा रसगोलकम् इति चिन्तनमात्रमेव कृतं, रसगोलकम् उपस्थितं,
सिंहः खादिष्यति इति चिन्तनमात्रमेव करणीयमस्ति, खादति एव। यदि कल्पना मूर्तरूपं प्राप्नोति चेत् एवं भवति। अतः स्वप्ने यत्किमपि अस्ति तत् मूर्तरूपं न प्राप्यते, अतः स्वप्नः इति उच्यते। इति सः यः किमपि आसीत् सा कल्पना मिथ्या इति कल्पितः एव इति, अतः स्वप्नकल्पितः इति उच्यते। इदानीं जीवस्य एवं प्रकारेण त्रिविधं स्वरूपं दृष्टम्। एकम् अयं जीवः इत्युक्ते बिम्बभूतं यत् चैतन्यमस्ति तदेव बिम्बभूत चैतन्यम् अंतःकरण उपाधिना प्रतिबिंबत्वेन भवति। इत्युक्ते मूलभूत चैतन्यमेव आभासत्वेन भवति। आभासः इत्युक्ते चैतन्यस्य एव भासस्येव भासः, तदेव आभासः। मूलभूतस्येव चैतन्यस्य एव तत्र आभासः भवति। अतः सः यः आभासः इत्युक्ते तत् यत् छिन्नं चैतन्यं, तच्छिन्नं चैतन्यं मूलरूपेण तु शुद्धम् एव चैतन्यम् अस्ति। तत्र तादात्म्यम् अहंकारः तादात्म्यम् अस्ति चेदपि, यथा प्रतिबिंब यदि दर्पणः अस्ति प्रतिबिंबनं भविष्यति, परन्तु समस्या कुतः भवति? दर्पणस्थम् अधिकृत्य अहम् इति चिन्तनेन, इत्युक्ते तादात्म्येन। यदा तादात्म्यं पश्यति तदा जनाः चित्रं दृष्ट्वा भूतकालं स्मरन्ति अनुक्षणम्। किमर्थं? तादात्म्यात्। तादात्म्यम् अधिकृत्य एव तत्र अयम् एषः इत्युक्ते यत् पूर्वं शुद्ध चैतन्यमिति आसीत् इदानीमपि अस्ति, परन्तु इदानीं तस्मात् आभासेन तेन प्रतिबिंबत्वेन इति किम् अभवत्? एतस्य एषा अपरा एका अवस्था आगता, यस्याम् अवस्थायां सः अहं मम इति करोति। अहमस्मि, एतत् मम अस्ति, एषः मम अस्ति इति अहंता ममता तत्र व्यवहारः। अतः तत्सर्वं व्यवहारम् अधिकृत्य तस्य एषा द्वितीया अवस्था भवत् व्यावहारिकी अवस्था। व्यवहारः पुनः सः एव यः तादात्म्यं प्राप्य इदानीं सः एव अग्रे स्वप्नं पश्यति, तस्मिन् समये अपि सः एव अस्ति। अतः सः एव स्वप्ने यः अस्ति सः स्वप्नकल्पितः इति उच्यते। एवं त्रिधा अत्र निर्दिष्टम्। एतदेव वक्तुमत्र किं वदति? त्रिविधः जीवः विज्ञेयः। एवं प्रकारेण जीवः त्रिविधः विज्ञेयः, त्रिप्रकारकः विज्ञेयः। इत्युक्ते अवच्छिन्नः जीवः इति एकम्, अपरं किं? चिदाभासरूपः जीवः इति अपरं, तृतीयं किं? स्वप्नकल्पितः जीवः इति तृतीयम्। स्पष्टम्? अवच्छिन्नः इति अवच्छिन्नपदस्य अर्थः अवगतः खलु? चिदाभासः इति चैतन्यस्य आभासः चिदाभासः। अस्माभिः पूर्वमपि बहुवारं चर्चितम् अयं श्लोकः। जीवः इति अर्थं कदा उच्यते? अधिष्ठान चैतन्यम् इति श्लोकः स्मर्यते।
आम उक्तवान् आसम् एकम् एक श्लोकमेकं सर्वदा स्मरन्तु इति स्मरणे अस्ति जीव विषये चैतन्यं यदधिष्ठानं स्मर्यते स्मर्यते चेत् वदन्तु। हम्म? इतः परं स्मरणीय। हाँ। चैतन्यं यदधिष्ठानं वदन्तु। चैतन्यं यदधिष्ठानं लिङ्गदेहस्य पुनः लिङ्गदेहश्च यः पुनः लिङ्गदेहश्च यः पुनः चिच्छाया लिङ्गदेहस्था इच्छाया लिङ्गदेहस्था चिच्छायालिङ्गदेहस्ताद् तत्संहो जीव उच्यते। तत्सङ्घो जीव उच्यते। चैतन्य चैतन्यधिष्ठानम् अधिष्ठान रूपम चैतन्यम चैतन्यम यत् अधिष्ठानम अस्ति अर्थात जीवः इति वक्तुम तस्य जीवस्य अथवा देहम अधिकृत्य यदा वयं व्यवहारं कुर्मः तदा भवतः मम अस्माकं सर्वेषां मूलम् अधिष्ठानं किमस्ति चैतन्यम्। पुनः लिङ्गदेहः सूक्ष्मदेहः इति द्वयम् अभवत् अर्थात आकाशः घटः इति द्वयम् अभवत् अथवा आकाशः यथा तथैव चैतन्यं घटः यथा तथैव अंतःकरणम् इति द्वयम् अभवत्। इदानीं अंतःकरणमस्ति तत्र प्रतिबिम्बनं भविष्यति अतः प्रतिबिम्बनं कुत्र भवति चैतन्येव चैतन्यमेव तद्रूपेण अंतःकरणं चैतन्येव अस्ति अतः अंतःकरणे चैतन्यस्यैव प्रतिबिम्बनं सर्वत्र तदेव उच्यते चैतन्यस्य आभासः। अतः अधिष्ठान चैतन्यम् अंतःकरणम् अनन्तरं तस्मिन् अधिष्ठान चैतन्ये अंतःकरणस्य प्रतिबिम्बनम् अवभासः आभासः इति एतत्त्रयं मेलयित्वा जीवः इति उच्यते। अतः अयं जीवः यः उक्तः जीवः सः वस्तुतः कः चैतन्यमेव तदेव चैतन्यम् अवच्छिन्नः इत्यत्र उच्यते। अतः अवच्छिन्नः इति चैतन्यं चेत् अवच्छिन्नः चिदाभासः इति तदेव चिदाभासः चैतन्यम् एव अवच्छिन्नं चैतन्यम् अवच्छिन्नं चित् आभासत्वेन यदा स्वीक्रियते अवच्छिन्न चिदाभासः। स्पष्टम् अवच्छिन्नं चैतन्यम् एव अवच्छिन्नः अवच्छिन्नं ब्रह्म तदेव अवच्छिन्नं ब्रह्म तस्य एव आभासत्वेन यदा स्वीकृति क्रियते तदा अवच्छिन्नं ब्रह्म आभासः अर्थात अवच्छिन्नं चैतन्यं तस्य आभासः अवच्छिन्न चिदाभासः इति। अतः तदेव चिदाभासत्वेन उच्यते। चैतन्यस्य आभासः चिदाभासः चित् चित् इत्युक्ते चितिः चित् चितेः आभासः चिदाभासः। तृतीयः अयं जीवः स्वप्नकल्पितः इति अतः त्रिविधः जीवः उच्यते। त्रिषु यदि पश्यामः एकस्य एव यदि कुत्रचित् बहुविध दर्पणानि स्थापितानि सन्ति चिन्तयतु दर्पणत्रयमस्ति
तत्र प्रवेशं करोति त्रिषु दर्पणेषु भवतः चित्रं दृश्यते खलु मूलं किम् मूलं तु एकमेव यस्मिन् स्थाने भवान् स्थितः अस्ति तदेव मूलम् अन्यत् सर्वं भवतः प्रतिबिम्बनम् अतः यदि दर्पण त्रिषु दर्पणेषु स्वीकृत्य यदा उच्यते तदा त्रिषु किं मूलं स्यात् त्रिषु इत्युक्ते त्रिषु दर्पणेषु अथवा दर्पणे दृश्यमानं चित्रं त्रिषु चित्रेषु किं मूलं स्यात् चित्रं तु एकमपि मूलं नास्ति परन्तु अहमेव यदि भिन्न भिन्न स्थानेषु अनेषां कृते दृष्टिपथे अस्मि तर्हि कः मूलः इति अस्माभिः विचारः करणीयः यदि एषः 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 इति जीवः त्रिविधः उक्तः तर्हि त्रिषु मुख्यः मूलः कः मूलं किं त्रिषु इति अन्वेष्टव्यं चेत् प्रथमः यः अस्ति तदेव मूलः इति अर्थात तत् मूलं चैतन्यम् इति ब्रह्म इति तृतीयः कः उक्तः स्वप्नकल्पितः अतः स्वप्नकल्पितः यः जीवः सः मिथ्या उत मूलम् मिथ्या एव अस्तु यः व्यवहारं करोति सः जीवः अपि मिथ्या उत मूलम् मिथ्या एव मूलं तु एकमेव भवितुमर्हति अतः एतदेव विवेकं कर्तुम् अत्र इदानीं सूचितम् आरम्भे तु केवलं भेदः दर्शितः त्रिविधः अयं जीवः एतेषु त्रिषु प्रथमः अवच्छिन्नः इति वास्तविकः विज्ञेयः द्वितीयः चिदाभासः सः तु न वास्तविकः इति विज्ञेयः तृतीयः स्वप्नकल्पितः सः तु स्पष्टः एव कथमपि वास्तविकः नास्ति इति विज्ञेयः अतः प्रथमः द्वितीयः तृतीयः इति विज्ञेयः जीवः इति उक्तम् इदानीम् अवच्छिन्नः कल्पितः व्यावहारिकः इति यत्किमपि वक्तुमिच्छति तस्य स्पष्टता अपि दातव्या भवति अवच्छिन्नः इत्युक्ते कः इति तत्सर्वं व्याख्यातुमिदम् अग्रिमश्लोकस्य इदानीम् आरम्भः अस्ति अग्रिमश्लोकम् अवच्छेदः कल्पितः स्यात् अवच्छेद्यं तु वास्तवम् तस्मिन् जीवत्वमारोपात् ब्रह्मत्वं तु स्वभावतः अवच्छेदः कल्पितः स्यात् अवच्छेद्यं तु वास्तवम् तस्मिन् जीवत्वम् आरोपात् ब्रह्मत्वं तु स्वभावतः इति पदच्छेदः अवच्छेदः कल्पितः स्यात् अनुमेयक्रमः सरलः एव अस्ति अवच्छेदः कल्पितः स्यात् अवच्छेद्यं तु वास्तवं स्यात् स्यात् इति अध्याहारः
तस्मिन् तस्मिन् इत्युक्ते यद् वास्तवम् अवच्छेद्यम् तस्मिन् जीवत्वम् आरोपात्, अर्थात तद्यत् अवच्छेद्यं तत्त्वं तदेव जीवः इति यदुच्यते तस्मिन् मूले तत्त्वे जीवः इति कथनं किम् अभवत्? वाचारम्भणम्। श्रुतिषु उच्यते वाचारम्भणं विकारो नामधेयम् मृत्तिकेत्येव सत्यम्, अर्थात केवलं व्यवहारः अस्ति, अतः तत् न वास्तविकम् इति, अतः जीवत्वमिति आरोपादस्ति, आरोपणमिति। एवं चेत् जीवः आरोपाद् यदा जीवः उच्यते तर्हि जीवः इति सत्यम् उत यस्मिन् जीवः इति उच्यते तदिति सत्यम्, किमिति सत्यम्? अतः उच्यते सत्यं तु उभयम् इति केवलम् आरोपद्वारा उच्यते, न जीवः अपि ब्रह्म एव अस्ति, परन्तु तस्मिन् जीवे तस्मिन् ब्रह्मणि यस्मात् कारणात् जीवत्वम् इति आरोपितम्, तत् माइनस करोतु, निष्कासयतु। निष्कासयति चेत् जीवः जीवः न ब्रह्म एव अस्ति, अतः यत् जीवत्वम् अत्र आरोपितं तस्मिन् यत् ब्रह्मत्वम् अस्ति तत् ब्रह्मत्वं तस्य जीवस्य चैतन्यता चेतनत्वं तत् किमस्ति? स्वभावतः। अतः अन्वयक्रमः तथैव भवेत्, जीवत्वम् आरोपात्, तस्मिन् जीवत्वम् आरोपात् ब्रह्मत्वं तु तस्य स्वभावतः इति अन्वयक्रमः। इदानीम् अर्थं पश्यामः। अवच्छेदः कल्पितः स्यात् इत्युक्ते एकमेव अद्वयं ब्रह्म अस्ति, चैतन्यम्। एकमेव अद्वयं ब्रह्म चैतन्यम्, तस्मिन् चैतन्ये एव यथा एकमेव सर्वव्यापकम् आकाशम् अथवा आकाशः, तस्मिन् आकाशे एव इदानीं सर्वं पश्यामः खलु, घटपटादिकं सर्वं, नदी पर्वतादिकं सर्वं, ग्रामनगरादिकं सर्वं, राज्यदेशादिकं सर्वं, पृथ्वी पृथिव्यां स्थितं सर्वं, तथैव पृथ्वी आकाशः द्युलोकादयः एतत् सर्वं कुत्र अस्ति? महाकाशे एव, आकाशे एव स्थितमस्ति। अतः यदा घटः आकाशे अस्ति तर्हि घट उपाधिमधिकृत्य घट सीमामधिकृत्य घटे विद्यमानः आकाशः घटाकाशः इति उच्यते। बहिः विद्यमानः आकाशः घटाकाशः एकः एव अस्ति, तथापि घटमधिकृत्य घटाकाशः इति उक्तम्। घटमधिकृत्य घटाकाशः इति उक्तम्। बहिः विद्यमानः आकाशः घटाकाशः इति द्वयं यदा पश्यामः, घटः यदा नष्टः भवति तदा घटाकाशः अपि नष्टः।
घटः यदा नष्टः भवति तदा घटाकाशः नष्टः इति न संभवति। घटे विद्यमानः आकाशः यः अस्ति सः आकाशः मूलरूपेण आकाशः एव अस्ति। तत्र भिन्नः आकाशः इति नास्ति। मूलरूपेण विद्यमानः आकाशः एव घटाकाशरूपेण उच्यते। अतः घटाकाशरूपेण यदा उच्यते तदा घटम् अधिकृत्य घटाकाशः उच्यते। घटः अस्ति इत्यस्मात् तत्र घटाकाशः इति प्रयोगः अर्थात् कल्पितः। घटः नष्टः चेत् आकाशः नष्टः न भवति। अतः घटम् अधिकृत्य आकाशं वयं द्विधा चिन्तयामः, महाकाशः घटाकाशः इति। महाकाशः एव वास्तविकः अस्ति। घट उपाधिम् अधिकृत्य तस्मिन् महाकाशे तस्मिन् आकाशे एव घटाकाशत्व इति आरोपणम् अभवत्। तद्वत् एव इत्युक्ते आकाशे एव यदि घटाकाशः इति वदामः, कर्काकाशः इति वदामः, गृहाकाशः इति वदामः, तर्हि किमस्ति? आकाशे एव गृह उपाधिम् अधिकृत्य आकाशे एव आरोपणं कृतम्। घट उपाधिम् अधिकृत्य आकाशे एव आरोपणं कृतम्। तथैव एकैकम् उपाधिम् अधिकृत्य अंतःकरणम् अधिकृत्य चैतन्ये अपि पुनः तस्य अंतःकरणस्य पृथक् पृथक् नाम अपि दत्तम्। जातिवाचकं नाम पश्यामः चेत् धेनुः, धेनुः तु सम्यक् अस्ति, परन्तु शुनकः, गर्दभः, इतोपि किञ्चित् वक्तुम् इच्छति चेत् सिंहः, पशवः सन्ति, तेषु पशुषु। तथैव मनुष्याः सन्ति, मनुष्येषु स्त्री पुरुषः, पुनः स्त्रीषु ब्राह्मणत्वेन क्षत्रियत्वेन विभागः कृतः, पुरुषेषु ब्राह्मणत्वेन क्षत्रियत्वेन विभागः कृतः। पुनः तेषु अपि एकैकम् अधिकृत्य एकैकस्य नाम दत्तम्। प्रसादः अथवा लता, ऋचा, आशा, उषा, रमेशः, दिनेशः इति एकैकं नाम दत्तम्। एतत् किमस्ति? एतस्य परिचयः एवं तावदेव। यतोहि भिन्नं भिन्नं दृश्यते। एकैकः घटः, इदानीं घटः नष्टः चेत् इत्युक्ते उपाधिः नष्ट, अग्रे उक्तं खलु, विद्यते हृदय ग्रन्थिश्छिद्यन्ते सर्व संशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इति उक्तं खलु। इदानीं परावरं दृष्टम्, उपाधि नष्टा, अंतःकरणं नष्टम् इति। अंतःकरणं नष्टं चेत् किम् अभवत्? चैतन्यमपि नष्टं, चैतन्यं नष्टम् इति न भवति। अतः तदेव यद् अवच्छिन्नम् अस्ति, अवच्छिन्न इति उच्यते अवच्छेदः। अतः एतस्मिन् परमात्मनि ब्रह्मणि अवच्छिन्नं यदुच्यते इत्युक्ते अवच्छिन्नं किं? ब्रह्म। केन? उपाधिना अवच्छिन्नं तद्यद् ब्रह्म। अतः अवच्छिन्नः वदतु अथवा अवच्छेदः वदतु, समानार्थी अस्ति, पर्यायवाची अस्ति। अतः अवच्छेदः इत्युक्ते तत् यत् ब्रह्म, यस्मिन् ब्रह्मणि अंतःकरण रूप उपाधिम् अधिकृत्य अवच्छेद कल्पना कृता। छिन्नता इति एका परिसीमा कल्पिता, सा परिसीमा यस्य कल्पिता सः एव अवच्छिन्नः।
अवच्छेदः। अतः अवच्छेदः कीदृक् भवेत्? कल्पितः भवेत्। उपाधिम् अधिकृत्य अत्र एवम् उक्तमिति। अवच्छेदः कल्पितः इत्युक्ते अवच्छेद जीवः कल्पितः इति अस्माभिः स्मरणीयम्। पूर्वश्लोकस्य अनुसन्धानं स्थापनीयम्। अवच्छेदः इत्युक्ते अवच्छेदः जीवः इति कल्पितः कल्पितः स्यात्। अवच्छेद्यम् अवच्छेद्यम् इत्युक्ते किम्? अवच्छेद्यम् इत्युक्ते उपाधिना यत् सीमाङ्कनं क्रियते, उपाधिना यत् छिद्यते, उपाधि द्वारा यथा घट द्वारा आकाशः छिद्यते, अतः घटाकाशः इति उच्यते खलु। कः छिद्यते? आकाशः। अतः घट द्वारा छेद्यं छेत्तुम् अर्ह्यम् अर्हम् इति छेद्यं छेत्तुं योग्यम्, अतः अर्हम्। छेद्यं घट द्वारा छेद्यम् आकाशम् अथवा छेद्यः आकाशः उभयलिंगी अस्ति। तथैव अंतःकरण द्वारा छेद्यं ब्रह्म चैतन्यम्, अतः ब्रह्म एव अवच्छेद्यम् इति भवति। पदार्थद्वयम् एकम् अवच्छेद्यम् इत्युक्ते ब्रह्म। तदेव ब्रह्म उपाधि द्वारा यदा छिद्यते तदा यत् छिद्यते यस्य छेदनं जातं तत् ब्रह्म किमुच्यते? अवच्छिन्नम् अथवा अवच्छेदः इति। अवच्छेदम् अवच्छेदः इति। अतः अवच्छेदः कल्पितः स्यात्। स्पष्टम्? अवच्छेद्यम् इत्युक्ते तत् यत् ब्रह्म उपाधिना यत् छिन्नमभवत् तच्छेद्यं तु ब्रह्म तु वास्तवम्। स्पष्टम्? इदानीं तस्मिन् तस्मिन् अर्थात् तद् यत् छेद्यं ब्रह्म, अवच्छेद्यं तद् यत् ब्रह्म, तस्मिन् ब्रह्मणि एव जीवत्वम् इति आरोपात् भवति। जीवत्वस्य आरोपणं भवति। जीवत्वस्य यदा आरोपणं भवति तदा जीवत्वेन जीवरूपेण यः उच्यते तस्मिन् जीव इति जीवत्वं यस्मादागतं, कस्मादागतं? अंतःकरणद्वारा उपाधिद्वारा। अतः तद् यदि निष्काश्यते तदा स्वभावतः जीवः ब्रह्म एव। एतदस्ति तत्त्वं पदार्थ निरूपणम्। एतदेव उच्यते तत्पदार्थ निरूपणं त्वं पदार्थ निरूपणं। तत् एव त्वम् इति व्यवह्रियते उपाधि द्वारा। विवेकः कृतः, विचारः कृतः, तदनन्तरं तेन किं प्राप्तं? तेन अहं यत् त्वं पदार्थः इति अहम् इति तत् त्वं पदार्थः तद् वास्तविकतया किमस्ति? तदेव अस्ति। अतः आत्मा परमात्मा इति उच्यते। इदानीम् उभयत्र भेदः कृतः। तदा वस्तुतः ब्रह्म एव चैतन्यमेव इति कथनस्य तात्पर्यम्। एतस्मिन् विषये अग्रे पुनः विचारः क्रियते। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ओम ओम। धन्यवादः स्वामी। धन्यवादः स्वामीजी। ओम धन्यवादः। धन्यवादः। धन्यवादः।
स्वामिनः कृते एक लघुप्रश्नः लिङ्गदेहः इत्युक्ते सूक्ष्मदेहः एवं किल आम् अस्तु तत्र ललितासहस्रनाम तत्रापि आगच्छति गणपरमेश्वर्याः लिङ्गदेहः इति